श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता। यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहंकृतिः निर्गुणश्च निराकारः साकारः गुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहंकृतिः निर्गुणश्च निराकारः साकारः गुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः। वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहंकृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहंकृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः। प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः। वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः। प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः। वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति। को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः गुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहङ्कृतिः निर्गुणश्च निराकारः साकारः गुणः स्वयं साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महाविराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां। सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा। त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर। प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहंकृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च देवास्त्रयः स्मृताः ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः। वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा। त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर। प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत् सगतिं विप्रपत्नीनां लभते नात्र संशयः। श्रीकृष्णस्तोत्रम्। त्वं ब्रह्म परमं धाम निरीहो निरहंकृतिः निर्गुणश्च निराकारः साकारः सगुणः स्वयं। साक्षिरूपश्च निर्लिप्तः परमात्मा निराकृतिः प्रकृतिः पुरुषस्त्वं च कारणं च तयोः परम्। सृष्टिस्थित्यविषये ये च च देवास्त्रयः स्मृताः। ते त्वदंशाः सर्वबीजाः ब्रह्मविष्णुमहेश्वराः। यस्य लोम्नां च विवरे चाखिलं विश्वमीश्वर। महावीराण महाविष्णुः त्वं तस्य जनको विभो। तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्परः। वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतुमिहेश्वरः। महदादे सृष्टिसूत्रं पञ्चतन्मात्रमेव च। बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः। सर्वशक्तीश्वरः सर्वः सर्वशक्त्याश्रयः सदा। त्वमनीः स्वयं ज्योतिः सर्वानन्दसनातनः। अहो आकारहीनस्त्वं सर्वविग्रहवानपि। सर्वेन्द्रियाणां विषयं जानासि नेन्द्रियी भवान्। सरस्वती जडीभूता यत्स्तोत्रे यन्निरूपणे। जडीभूतो महेशश्च शेषो धर्मो विधि स्वयं। पार्वती कमला राधा सावित्री वेदसूरपि। वेदश्च जडतां याति को वा शक्ता विपश्चितः। वयं किं स्तवनं कुर्मः स्त्रियः प्राणेश्वरेश्वर। प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु। विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यः पठेत्। सगतिं विप्रपत्नीनां लभते नात्र संशयः।